वेल्कम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते स्वागतं व्याहरामः। जे रामकृष्णः इत्यभिधानकः अयं जनः तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरणविभागे आचार्यपदे वर्तते। सम्प्रति महाभाष्यस्य सप्तमे आह्निके मिदचोन्त्यात्परः इति सूत्रे परादित्व पूर्वान्तत्वपक्षौ आश्रित्य पाठः प्रचलिष्यति। अस्य पाठस्य मुख्यांशाः भवन्ति यथा त्रपुणे जतुने इत्यादौ गुणः प्राप्नोति, नाम मिदचोन्त्यात्परः इति नियमानुसारेण ये मिदागमाः विहिताः तेषां मिदागमानां परादित्वपक्षे सप्तदोषाः सम्भवन्ति इति। तत्र आद्यः दोषः त्रपुणे जतुने इत्यादौ गुणः प्राप्नोति। द्वितीयः दोषः अतिसखीनि इत्यत्र वृद्धिः प्राप्नोति। तृतीयः त्रपुणि जतुनि इत्यादौ सप्तमी विभक्त्यन्ते औत्वं प्राप्नोति। चतुर्थः कुण्डानि वनानि इत्यादौ दीर्घः न प्राप्नोति। पंचमः दोषः तातापिण्डानाम् इत्यादौ नकारलोपस्य अनापत्तिः। षष्ठः दोषः वहल्यः इत्यादौ अनुस्वार अनापत्तिः। अंतिमः अर्थात् सप्तमः दोषः अस्ति त्रपुणी जतुनी इत्युक्ते नपुंसकलिङ्गे प्रथमा विभक्ति द्विवचने अथवा द्वितीया विभक्ति द्विवचने त्रपुणी जतुनी इत्यादौ शीभावः न प्राप्नोति इति सप्तदोषाः सम्भवन्ति इति हेतोः तं पक्षं परित्यज्य पूर्वान्तत्वपक्षः समाश्रितः। अत्र अस्य पाठस्य आरम्भात् प्राक् उपोद्घातत्वरूपेण केचिदंशाः प्रतिपादयितुम् अभिलषामि। मिदागमानां विषये पक्षत्रयस्य सम्भवः प्रागुक्तः, नाम अनवयवत्वपक्षः, परादित्वपक्षः, पूर्वान्तत्वपक्षः इति। तत्र अनवयवत्वपक्षस्य अभ्युपगमे पञ्चदोषाः सम्भवन्ति इति हेतोः सः पक्षः परित्यक्तः। तत् स्थाने परादित्वपक्षः स्वीक्रियते चेत् तदानीं सप्तदोषाः आयान्ति। अतः परादित्वपक्षोऽपि न युज्यते इति हेतोः सिद्धान्ते पूर्वान्तत्वपक्ष एव समाश्रयणीयः इति जातम्। एवं स्थिते यद्यपि पूर्वान्तत्वपक्षेपि दोषद्वयमस्ति, किन्तु तद्दोषद्वयम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया वारयितुं शक्यते इति हेतोः परमसिद्धान्ते पूर्वान्तत्वपक्ष एव समाश्रितः। एते सर्वेप्यंशाः अस्मिन् पाठे विस्तरेण विचार्यन्ते। अत्र परादित्वपक्षे भगवता वार्तिककृता एवं दोषः प्रदर्शितः वार्तिकेन। कथम् इत्युक्ते परादौ गुणवृद्ध्यौत्वदीर्घनलोपानुस्वारशीभावेन कारप्रतिषेधाः इति। अत्र आदौ एवं विग्रहः कर्तव्यः, शीभावे नकारप्रतिषेधः, शीभावे नकारप्रतिषेधः इति। अत्र वस्तुतः अक्षेषु शौण्डः अक्षशौण्डः इत्यादिषु स्थलेषु यदा सप्तमी तत्पुरुषसमासः क्रियते तदानीं
कुर्तद्यत समासाश्च इति सूत्रानुसारेण प्रातिपदिकसंज्ञायां सर्वत्रापि लुग् विधातव्यः सुपाम्। एवम् अत्रापि शीभावे नकारप्रतिषेधः इत्यत्र सप्तमी यः नाम ङि इति प्रत्ययः यः श्रूयते तस्यापि लुक् कर्तव्यः, किन्तु आर्षत्वात् अत्र सप्तम्याः न लुकु तेन शीभावे नकारप्रतिषेधः इति भवति, अन्यथा शीभावनकारप्रतिषेधः इति वक्तव्यः स्यात्। एतावता यदा शीभावे नकारप्रतिषेधः शीभावे नकारप्रतिषेधः इति सप्तमी तत्पुरुषः स्वीकृतः, तदनन्तरं गुणश्च वृद्धिश्च औत्वञ्च दीर्घश्च नलोपश्च अनुस्वारश्च शीभावे नकारप्रतिषेधश्च गुणवृद्ध्यौत्वदीर्घनलोपानुस्वारशीभावे नकारप्रतिषेधाः इत्येवं रीत्या द्वन्द्वसमासः अत्र स्वीक्रियते। तथा च सप्तमी तत्पुरुषगर्भित इतरेतरयोगद्वन्द्वः अत्र वर्तते इति। एवं स्थिते अत्र शङ्का आयाति, शीभावे नकारप्रतिषेधः इति वस्तुतः नकारप्रतिषेधः इति एक एव अंशः, तथा च एकवचनान्तेन भाव्यं प्रतिषेधशब्दे, किन्तु अत्र बहुवचनान्तः दृश्यते। कथम् इत्युक्ते बहुवचनान्तप्रयोगः किमर्थः इत्युक्ते एते सप्त दोषस्थानानि सन्ति इति विवरयितुं वस्तुतः अत्र बहुवचनान्तप्रयोगः कृतः। एकवचनान्तप्रयोगेणापि अभीष्टः अर्थः सिद्ध्यत्येव। इदानीं सप्तानामपि दोषाणाम् एकैकशः विवरणं क्रियते। आदौ आद्यः दोषः भवति, यदि परादिः गुणः प्रतिषेध्यः त्रपुणे जतुने तुम्बुरुणे घेङ् इति गुणः प्राप्नोति इति वचनं। नाम विदागमानां परादित्वपक्षे आद्यः एवं दोषः। अत्र वस्तुतः शेषोऽघ्यसखि इति सूत्रम्। अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ तदन्तं सखिवर्ज्यं घिसंज्ञं स्यात् इति घिसंज्ञा विधायकं सूत्रम्। तदनुसारेण इकारान्तस्य हरिशब्दस्य उकारान्तस्य शम्भुशब्दस्य इत्येवम् इदन्त उदन्तानां शब्दानां घिसंज्ञा वर्तते। यदा घिसंज्ञा वर्तते तदानीम् आङ्गोनास्त्रियां घेर्ङिति अच्चघेः इत्यादीनि घिसंज्ञानिमित्तकार्याणि तत्र प्रवर्तन्ते इति तु सिद्धम्। सम्प्रति त्रपु जतु तुम्बुरु इति त्रयोऽपि शब्दाः उकारान्त नपुंसकलिङ्गाः। एतेभ्यः प्रातिपदिकेभ्यः चतुर्थी विभक्ति एकवचने ङे प्रत्ययः क्रियते। तत्र ङकारस्य अनुबन्धलोपे त्रपु ए इति स्थिते इकोच विभक्तौ इगन्धस्य क्लीबस्य नुम् आगमः स्यात् अजादौ विभक्तौ इति सूत्रानुसारेण नुम् आगमः क्रियते। नुम् आगमः मित् उकारमकारयोः अनुबन्धलोपे नकारमात्रं तिष्ठति। अयं नकारः यदि परादिः स्यात् इत्युक्ते ङे इत्यस्य अवयवः स्यात् तर्हि त्रपु ने इति विभागः कर्तव्यः। इदानीं त्रपु जतु तुम्बुरु सर्वत्रापि नुमागमानन्तरमपि उकारान्तत्वमेव अस्ति इति कारणेन पूर्वोक्तया रीत्या शेषोऽघ्यसखि इति सूत्रेण घिसंज्ञायां सत्यां घेर्ङिति इति सूत्रेण यथा हरये शम्भवे इत्यत्र गुणः कृतः तद्वत् अत्रापि गुणः प्राप्नोति इति अयं दोषः। यद्यपि अत्र प्रश्नः आयाति, भोः
ङिति प्रत्यये परे गुणः इत्युक्तं सम्प्रति यदा नुं क्रियते नाम उकारान्तस्य प्रातिपदिकस्य ङित् प्रत्ययस्य च व्यवधायकत्वेन आगमः नुमागमः अस्ति किल कथम् अत्र गुणस्य प्रसङ्गः इति चेत् यद्यपि नुमागमः मध्ये व्यवधायकमिव अस्ति किन्तु यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ति इति परिभाषाम् आश्रित्य अयं नुमागमः विभक्तेः अवयवः भवति इति हेतोः अयमपि विभक्तित्वेन गृह्यते अतः विभक्तिपरत्वम् अस्ति इति हेतोः नाम ङित् प्रत्यये परत्वम् अस्ति इति हेतोः अवश्यं घेर्गति इति सूत्रेण गुणः प्राप्नोत्येव इति अयं दोषः नाम प्रथमः दोषः अत्र वर्तते मिदागमानां परादित्वपक्षे। एवं परादित्वपक्षे द्वितीयः दोषः अस्ति वृद्धिः प्राप्नोति इत्याख्यः दोषः। वृद्धिः प्रतिषेध्या अतिसखीन ब्राह्मणकुलानि सख्युरसंबुद्धौ इति णित्वे अचोङिति वृद्धिः प्राप्नोति इति। अयमाशयः सख्युरसंबुद्धौ इति सूत्रम्। सख्युः अंगात् परं संबुद्धिवर्ज्यं सर्वनामस्थानं णिद्वत् स्यात् इति सूत्रार्थः। यथा सखा सखायौ सखायः इत्यादिषु सखायौ इत्यत्र सखायः इत्यादिषु च स्पष्टं प्रक्रिया ज्ञातुं शक्यते। यथा सखी इति प्रातिपदिकं प्रथमाविभक्ते एकवचने औ प्रत्ययः सखी औ अयम् औ प्रत्ययः सर्वनामस्थान संज्ञकः सुनपुंसकस्य इति सूत्रानुसारेण सर्वनामस्थानसंज्ञको भवति संबुद्धिभिन्नश्चायमिति हेतोः अनेन सूत्रेण अर्थात् सख्युरसंबुद्धमिति सूत्रेण तत्र सर्वनामस्थानसंज्ञा णिद्वद्भावः वर्तते औ प्रत्ययस्य। यदा णिद्वद्भावः अस्ति सख्युरसंबुद्धमिति सूत्रेण अचोङिति सूत्रानुसारम् इकारस्य वृद्धिर्भवति। कुतः सखी अजन्तं जातम् एवं णित्प्रत्ययपरत्वम् अस्ति इति हेतोः अजन्तस्य अङ्गस्य सखी इत्यत्र इकारस्य ऊर्ध्वौ सत्याम् ऐकारे एचो अयवायवः इति सूत्रेण आयि आदेशे च सखायु औ सखायौ सखायः सखायं सखायौ इत्येवं रीत्या सखिशब्दे सख्युरसंबुद्धः इति सूत्रानुसारेण णिद्वद्भावः अचोङिति सूत्रेण वृद्धिश्च प्रवर्तते इति प्रक्रिया तत्र वर्तते। सम्प्रति अतिसखीनि ब्राह्मणकुलानि नाम सखीन् अतिक्रान्तानि कानिचन कुलानि इत्यस्मिन् अर्थे अत्यादयः क्रान्ताद्यर्थे द्वितीयया इति सूत्रान् इति वार्तिकानुसारेण प्रादिसमासे कृते अतिसखि इति प्रातिपदिकं वार्यशब्दवत् अतिसखि अतिसखिनी अतिसखीनि इति तत्र शब्दरूपाणि भवन्ति। सम्प्रति अतिसखि इति इकारान्त नपुंसकलिङ्गं प्रातिपदिकं तस्मात् जस् प्रत्ययः प्रथमा बहुवचने जशोषिः इति सूत्रेण जसः स्थाने शि आदेशः शकारस्य नुबन्धलोपे अतिसखि इति स्थिते पूर्वोक्तया रीत्या नुमागमे कृते अयञ्च नुमागमः परादिः इति भवति चेत् इकारस्य अवयवः भवति तथा च अतिसखि नि इति स्थिते सख्युरसंबुद्धौ सख्युः अंगात् परं संबुद्धिवर्जनं सर्वनामस्थानं णिद्वत् स्यात् इति अत्र वस्तुतः शि सर्वनामस्थानम् इति सूत्रानुसारेण शि इत्यस्य सर्वनामस्थानसंज्ञा वर्तते। अतः नुमागमस्य परादित्वपक्षे अत्र पूर्वं विद्यमानं सखशब्दमाश्रित्य णिद्वद्भावे कृते अचोङिति सूत्रेण ऊर्ध्वौ कृतायाम् अनभीष्टं रूपं स्यात्। इष्टं तु रूपम् अतिसखीनि इति तच्च न सिद्ध्येत् इति हेतोः मिदागमानां परादित्वपक्षे वृद्धिः प्राप्नोति इत्याख्यः अयं द्वितीयः दोषः आगतः। एवं तृतीयः दोषः अस्ति औत्वं प्राप्नोति। कदा? परादित्वपक्षे औत्वञ्च प्रतिषेध्यं त्रपुणि जतुनि तुम्बुरिणि इदुद्भ्याम् औत् अच्छघेः इत्यौत्वं प्राप्नोति इति भाष्यपङ्क्तिः। अत्र पूर्वोक्तया रीत्या
शेषोऽघ्यसखी इति सूत्रेण ह्रस्व इकारान्तानाम् उकारान्तानां च प्रातिपदिकानां यदा घ्यसंज्ञा उक्ता तदानीं सप्तमी विभक्ति एकवचने अच्छघेः इदुभ्यामुत्र सिङेः औत् स्यात् घेरन्तादेशश्च अकारः इति सूत्रार्थः। यथा हरिशब्दं स्वीकुर्मश्चेत् हरि ङि एवं शम्भुशब्दस्वीकारे शम्भु ङि अत्र प्रागुक्तया रीत्या घ्यसंज्ञा अस्ति इति हेतोः अच्छघेः इदुभ्यां नाम इकारान्तात् प्रातिपदिकात् उकारान्तात् च प्रातिपदिकात् घ्यसंज्ञकात् परस्य ङि इति प्रत्ययस्य स्थाने सप्तमी विभक्ति एकवचनस्य ङि इति प्रत्ययस्य स्थाने औ आदेशः भवति। तथा प्रातिपदिके विद्यमानस्य इकारस्य अथवा अकारस्य स्थाने उकारस्य स्थाने अकारादेश यदा भवति नाम हरि ङि इति स्थिते हरि औ इकारस्य स्थाने अकारादेशे हर औ ऊर्ध्वे च ऊर्ध्वौ कृतायां हरौ इति सिद्ध्यते। एवं शम्भु ङि अत्र ङि स्थाने औ आदेशः शम्भु औ एवं उकारस्य स्थाने अनेनैव सूत्रेण अकारादेशे शम्भ औ ऊर्ध्वे सूत्रेण ऊर्ध्वौ कृतायां शम्भौ इति रूपं तत्र यथा सिद्ध्यति। एवं त्रपु जतु तुम्बुरु इत्यादीनि नपुंसकलिङ्गप्रातिपदिकानि यानि सन्ति अत्रापि प्रागुक्तया रीत्या शेषोऽघ्यसखी सूत्रेण घ्यसंज्ञायां सत्यां सप्तमविभक्ति एकवचनवर्तम् आश्रित्य अच्छघेः इदुभ्यामुत्र सिङेः औत् स्यात् घेरन्तादेशश्चकारः इत्येवं सप्तमविभक्ति एकवचनस्य ङि इत्यस्य स्थाने औ आदेशः एवं त्रपु जतु तुम्बुरि इत्यत्र अन्ते यः उकारः श्रूयते तस्य उकारस्य स्थाने अकारादेशश्च प्राप्नोति तथा च अनभीष्टं रूपं स्यात् इति हेतोः परादित्वपक्षे तृतीयः अयं दोषः औत्वं प्राप्नोति इति। एवं चतुर्थः दोषः यथा परादित्वे दीर्घः न प्राप्नोति इति। दीर्घत्वं च न सिद्ध्यति कुण्डानि वनानि नोपधायाः सर्वनामस्थाने च सम्बुद्धौ दीर्घत्वं न प्राप्नोति इति चेत् मा भूदेवम् अतो दीर्घो यै सुपच इत्येवं भविष्यति इति चेत् इह तर्हि अस्थीनि दधीनि प्रियसखीनि ब्राह्मणकुलानि इति भाष्यपङ्क्तयः। इदानीम् अत्र विवरणं दीयते। कुण्ड वन इति अकारान्त नपुंसकलिङ्गे द्वे प्रातिपदिके एताभ्यां प्रातिपदिकाभ्यां प्रथमाविभक्ति बहुवचने अथवा द्वितीया भक्ति बहुवचने वा जस् प्रत्ययं शस् प्रत्यय वा कुर्ते सति जस् शशोषिः इति सूत्रेण जस् शस् अनयोरुभयोः स्थाने शि आदेशे सिद्धं रूपम् आदौ पश्यामः। कुण्ड इ वन इ इति स्थिते इदानीं नपुंसकस्य झलचः झलन्तस्य अजन्तस्य च क्लीबस्य नुमागमस्य इति नुमागमे कृते कुण्डन् इ वनन् इ सर्वनामस्थाने चासंबुद्धः सूत्रेणोपधायाः दीर्घे कृते कुण्डान् इ कुण्डानि एवं वनान् इ वनानि इत्येवं रीत्या अभीष्टानि रूपाणि सन्ति। एवं स्थिते यदि अयं नुमागमः पूर्वोक्तया रीत्या परादिः भवति इत्युक्ते शि प्रत्ययस्य आद्यवयवत्वेन अयं यदि स्वीक्रियते चेत् तर्हि सर्वनामस्थाने चासंबुद्धः इति सूत्रेण दीर्घः न सिद्ध्यति। कुतः इत्युक्ते नकारान्तस्य उपधायाः दीर्घः स्यात् इत्युक्तम्। यदा तु नुम् आगमसम्बद्धः नकारः परादिः जातः अयं कुण्ड वन इति शब्दः यः वर्तते अकारान्त एव अस्ति नकारान्तः नास्ति इति हेतोः नान्त उपधात्वं नान्तत्वमेव नास्ति इति हेतोः सर्वनामस्थाने चासंबुद्धः सूत्रेण अत्र दीर्घः न प्राप्नोति इति। तदुपरि शङ्का भवति, भोः अत्र दीर्घः अपेक्षितः भवति। भास्तु इदं सूत्रं सर्वनामस्थाने चासंबुद्धः सूत्रं मास्तु अन्यदेकं सूत्रं वर्तते। कथं? सुपि च यथा
रामाभ्याम इत्यत्र रामाय इत्यत्र च ययादौ सुपपरे अकारान्तस्य अंगस्य दीर्घः स्यात् तद्रीत्या प्रकृतेपि कुण्ड इति वर्तते। यदि नुमागमः परादिः जातः नि इति वर्तते, नि नाम यै भवति, यवरट् लण् ञम ङ नम जभै एतावता यै प्रत्ययहारे नकारोऽप्यस्ति इति हेतोः अयं प्रत्ययः नाम नि इति प्रत्ययः ययादिर्भवति इति हेतोः ययादौ सुपिपरे अदन्तं वर्तते। अदन्तस्य अङ्गस्य दीर्घस्य सूत्रेण दीर्घः सुशक एव, अतः परादित्वपक्षे दोषः नास्ति। इति चेत् सत्यं भवदुक्तं कुण्डानि वनानि इत्यत्र कथञ्चित् दोषः वारयितुं शक्यते, किन्तु अस्थीनि दधीनि प्रियसखीनि इत्यादिषु दीर्घः न प्राप्नोति। कथम्? अत्रापि प्रक्रियां पश्यामः। इकारान्त नपुंसकलिङ्गः अस्ति शब्दः अथवा दधि शब्दः अथवा प्रियसखी शब्दः। सम्प्रति इकारान्त नपुंसकलिङ्गम् अस्ति इति शब्दं स्वीकुर्मः। तस्मात् पूर्वोक्तया रीत्या प्रथमा बहुवचने अथवा द्वितीया बहुवचने जश्शोः स्थाने जश्शोषिः इति सूत्रेण शि आदेशे सति अस्ति इ। इदानीं नपुंसकस्य झलति सूत्रेण यदा नुमागमः क्रियते अयं नुमागमः परादिः भवति चेत् अस्थिन् इ अस्ति नि। सुपि च इति सूत्रेण दीर्घः कुत्र प्रवर्तते? अदन्तस्य अङ्गस्य दीर्घः इति सूत्रार्थः। सम्प्रति अस्ति दधि प्रियसखी इत्यादीनि प्रातिपदिकानि यानि सन्ति इमानि च न अकारान्तानि किन्तु इदन्तानि इति हेतोः अत्र दीर्घानां सर्वनामस्थाने च सम्बुद्धेति सूत्रेण दीर्घइष्टः सः न प्राप्नोति इति हेतोः मिदागमानां परादित्वपक्षे अयं दोषः अवशिष्टः एव। सम्प्रति पञ्चमः दोषः परादित्वे नलोपः न प्राप्नोति। नलोपः नलोपश्च न सिद्ध्यति। अग्ने त्रीते वाजिनी त्रिशधस्था ताता पिण्डानाम् इति वैदिकोऽयं प्रयोगः। अत्र वस्तुतः हे अग्ने इति अग्निं सम्बोध्य इदमुच्यते। त्रि नाम त्रीणि इत्यर्थः। लोके त्रीणि इति यद्वर्तते वेदे त्रि। एवं वाजि वाजिनी वाजीनि वाजिनी वाजिनीनि वाजि वाजिनी वाजिनीनि अत्रापि वाजिनी इति लोके वेदे। एवं तानि तानि इति वक्तव्ये ता ता नाम अत्र प्रक्रिया उच्यते। इदानीं लौकिकशब्दानां प्रक्रियाम् आदौ पश्यामः। कथम् इत्युक्ते इकारान्त नपुंसकलिङ्गः त्रिशब्दः नित्यं बहुवचनान्तः। त्रि जस् जश्शोषिः त्रि इ श्री सर्वनामस्थानम्। इदानीं नपुंसकस्य झलचः झलन्तस्य अजन्तस्य क्लीबस्य नुमागमस्य सर्वनामस्थाने परे नुमागमे कृते त्रीन् सिद्धान्ते पूर्वान्तत्वं त्रीन् सर्वनामस्थाने च शब्दसूत्रेण बुधायाः दीर्घे कृते त्रीन् अट्कुप् सूत्रेण कृते त्रीणि इति लोके। एवं तानि तानि अत्रापि एवमेव। दकारान्त नपुंसकलिङ्गः तद् शब्दः तत् ते तानि तत् ते तानि। तद् जस् जशोषिः एवं तद् इ। इदानीं त्यदादीनाम् अह येषाम् अकारः अन्तादेशः स्याद् विभक्तौ इति सूत्रानुसारेण तद् इत्यत्र दकारस्य स्थाने अकारादेशः विधीयते। त अ अतोवणे सूत्रेण पररूपे सति त। इदानीं नपुंसकस्य झलसूत्रेण नुमागमे कृते तन् इ। अनन्तरं सर्वनामस्थाने च आशब्दसूत्रेण बुधाय दीर्घे कृते तान् इ तानि। एतावता त्रीणि शधस्थानि तानि तानि इत्येवं रीत्या लोके प्रयोगाः भवन्ति। वेदे तु अत्र सर्वत्रापि जस्यः वर्तते। जसः स्थाने यः शि आदेशः उक्तः तस्य शि इत्यै प्रत्ययस्य शेश्छन्दसि बहुलम् इति सूत्रेण लोपः क्रियते। एकत्र पश्यामः यथा त्रि इति शब्दं स्वीकुर्मः। त्रि
जस् त्रि षि इदानीं षि इत्यस्य शेषच्छन्दस् वर्णसूत्रेण लोपे सति त्रि इति स्थिते इदानीं पूर्वोक्तया रीत्या नपुंसकस्य झलसूत्रेण नुमागमः क्रियते त्रिन् इ अयं नुमागमः कुत्र प्रवर्तते इत्युक्ते यदि परादिः स्यात् चेत् तर्हि नाम षि इत्यत्र तस्य अवयवः भवति तस्य अवयवः इत्युक्ते प्रत्ययलक्षणे यदा तस्य अवयवः भवति प्रातिपदिकस्य अन्ते नास्ति इति हेतोः नलोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकां यत् पदं तदन्तस्य नकारस्य लोपः स्यादिति प्रातिपदिकान्ते नकारः लोपः नास्ति इति हेतोः अत्र नकारस्य लोपः नाम त्रीणि इत्यत्र वा तानि इत्यत्र वा न प्राप्नोति इति हेतोः न लोपः सूत्रे यतोहि यदि पूर्वान्तः भवति चेत् तर्हि नकारः अन्ते भवति इति हेतोः नान्तं प्रातिपदिकं भवति लोपः वक्तुं शक्येत परादित्वपक्षे तु अयं नकारान्तः नास्ति इति हेतोः लोपो न स्यात् इति पञ्चमोऽयं दोषः षष्ठः दोषः परादित्वे अनुस्वारः न सिद्ध्यति अनुस्वारस्य न सिद्ध्यति द्विषन्तपः परन्तपः मोनुस्वारो हलीत्यनुस्वारो न प्राप्नोति मा भूदेव नश्चापदान्तस्य लीत्यनुस्वारो भविष्यति यस्तर्हि न झल्परः वहन्ल्यः गौः अभ्रंलिहो वायुः इति भाष्यपङ्क्तेः अयमाशयः मोनुस्वारः इति सूत्रम् मकारान्तस्य पदस्य अनुस्वारः स्यात् हलिपरे यथा हरिं वन्दे अत्र हरिम् इति मकारः अस्ति हल् वन्दे इत्यत्र वकारः हल् अस्ति अतः मकारस्य स्थाने अनुस्वारे कृते सति हरिं वन्दे इत्यभीष्टं रूपं सर्वत्रापि लोके प्रयोगः अस्ति एवं स्थिते द्विषन्तपः परन्तपः इत्यत्र अयं लोपः न प्राप्नोति कथं न प्राप्नोति इति चेत् किञ्चित् प्रक्रियां पश्यामः अत्र द्विषन्तौ द्विषन्तः द्विषन्तं द्विषन्तौ द्विषतः इति द्विषन्तं तापयति इत्यस्मिन् अर्थे द्विषत् अम् इति कर्मोपपदपूर्वकात् तप धातोः निजन्ता तापयति न्विजन्तात् द्विषत्परयोस्तापेः इति सूत्रेण खच् प्रत्ययः क्रियते खच् प्रत्यये खकारचकारे रणबन्धलोपे अ मात्रं तिष्ठति इदानीं प्रक्रिया कथमस्ति द्विषत् अम् इ तप् अ इति वर्तते इदानीं खच् प्रत्ययः कृत्प्रत्ययः भवति इति हेतोः कुर्तद्धितसमासाश्चैति सूत्रेण समुदायस्य प्रातिपदिकसंज्ञा ततः सुपो धातुप्रातिसूत्रेण अम् इत्यस्य लुक् भवति अनन्तरं तप् धातोः निच् अस्ति किल अत्र अत उपधायाः इति सूत्रेण उपधायाः अकारस्य वृद्धिः कृता ताप् अनन्तरं निच् वर्तते खच् प्रत्ययस्य वर्तते नेरनिटि अनिडादौ आर्धादिकपरे नेह लोपः स्यात् इति सूत्रानुसारेण निचः लोपे सति इदानीं कथं वर्तते इत्युक्ते नाम द्विषत् तप् अ इति वर्तते ताप् अ इति वर्तते खचि ह्रस्वः इति सूत्रानुसारेण ताप् इत्यत्र नाम अत उपधायाः इति सूत्रानुसारेण अकारस्य या वृद्धिः कृता आकाररूपवर्णः तत्र तस्य वृद्धौ तप् अ इदानीम् अरुर्द्विषदन्तस्य मुं सूत्रम् अरुर्द्विषत् अजन्तस्य मुम् अरुषः द्विषतः अजन्तस्य मुम् आगमः स्यात् खिदन्ते उत्तरपदे परे अतः खिदन्तर उत्तरपदमत्र पर वर्तते इति हेतोः मुम् आगमे कृते सिद्धान्ते रूपं पश्यामः द्विषत् मुम् कुत्र भवति इत्युक्ते वस्तुतः सिद्धान्ते तु मिदचोन्त्यात् परः अन्त्यादचः परो भवति अयं मुमागमः यदि परादिः स्यात् चेत् नाम द्विषत् तपु नाम तकारस्य आदिः यदि भवति चेत् तर्हि
मान्तत्वाभावात् मकारान्तत्वं नास्ति मोनुस्वारहितसूत्रेण नाम द्विषत् मुम् मोनुस्वारहितसूत्रानुसारेण तत्र अनुस्वारः न स्यात् इत्याक्षेपः। तदानीम् उच्यते भोः तेन सूत्रेण मास्तु अन्यदेकं सूत्रं वर्तते नश्चापदान्तस्य झलि नस्य मस्य च अपदान्तस्य झलि परे अनुस्वारः इति। नाम अस्य पदान्तत्वं मास्तु परस्य आदरेव भवतु अथापि क्लेशः नास्ति। कुतः इत्युक्ते अपदान्ते विद्यमानस्य नकारस्य झलि परे तकारे परे अनुस्वारः वक्तुं शक्यते। एतावता द्विषन्तपैतरूपं सिद्ध्यते वा? सत्यं तत्र सिद्ध्यति, किन्तु वहं लिहः अभ्रं लिहः इत्यत्र अनुस्वारः न प्राप्नोति इति। अत्र वहं नाम स्कन्धम् इत्यर्थः। वहं स्कन्धं लेढि लिह आस्वादने इत्यर्थे एवं अभ्रं लेढि इत्यर्थे च अर्थद्वये वहं लेढि अभ्रं लेढि इत्यर्थे वहाभ्रे लिहः इति सूत्रेण खश् प्रत्ययः प्रवर्तते। इतः पूर्वं यः प्रत्ययः उक्तः स तु खच् चित्, अयं तु चित् नास्ति षित् भवतु, एतावता खश् प्रत्ययः भवति। ततः इदानीं किं जातं? वह अम् एवं लिह् आ इति स्थिते पूर्वोक्तया रीत्या कुर्दृसमासस्य प्रातिसंज्ञा भवति, लुक् भवति, अनन्तरं सुब्लुक् भवति। इदानीं मुमागमः नाम वस्तुतः सिद्धान्ते वहन्लिहः इत्यत्र सुब्लुक् मुम् आगमः क्रियते। तत्र अरुर्द्विषदन्तस्य मुम् इति सूत्रानुसरणीयः यः मुम् नाम मकारः कृतः यदि सः पदान्तः भवति चेत् मोनुस्वारहितसूत्रेण अनुस्वारः स्यात्, किन्तु पदान्ते नास्ति परादित्वपक्षे। भवतु पूर्वोक्तया रीत्या नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारं कुर्मः इत्युक्ते तदपि सूत्रम् अत्र न प्रवर्तते। कुतः? झलि परे तत्सूत्रं प्रवर्तते। लिहः इत्यत्र यः लकारः अस्ति सः झल् नास्ति इति हेतोः तेनापि सूत्रेण अत्र अनुस्वारः वक्तुं न शक्यते। अतः वहं लिहः अभ्रं लिहः इत्यत्र परादित्वपक्षे नाम मिदागमानां परादित्वपक्षे अनुस्वारस्य अनापत्तिर्दोषः। अत्र प्रसङ्गात् मेघदूते दृष्टः प्रयोगः प्रस्तूयते। अन्तस्तोयं मणिभवयस्तुङ्गमभ्रं लिहाः प्रासादास्त्वं त्वां तुलयितुमलं यत्र तैस्तैर्विशेषैः। अत्र महानुभावेन कालिदासेन अभ्रं लिह इति शब्दस्य प्रयोगः कृतः, सोऽपि महावैयाकरणः इत्यत्र नास्ति शङ्का। सम्प्रति एतावता किं जातमित्युक्ते यदि मिदागमाः परादित्वेन स्वीक्रियन्ते चेत् अनुस्वारः न सिद्ध्यति इति दोषः अवशिष्टः। अनन्तरम् अन्तिमः अर्थात् सप्तमः अयं दोषः भवति परादित्वपक्षे। कथम् इत्युक्ते शीभावेन कारप्रतिषेधः। शीभावेन कारप्रतिषेधो वक्तव्यः त्रपुणी जतुनी तुम्बुरुणी सनुं कस्य शीभावः प्राप्नोति इति। अत्र त्रपु जतु तुम्बुरु पूर्वोक्तया रीत्या एते सर्वेपि नपुंसके उदन्ताः शब्दाः। एतेभ्यः प्रथमभक्तिद्विवचने अथवा द्वितीयाभक्तिद्विवचने वा औ प्रत्ययः क्रियते। त्रपु औ जतु औ तुम्बुरु औ। इदानीम् अत्र कार्यद्वयं प्राप्नोति। किं तत् कार्यद्वयम् इति चेत् नुमागमः प्राप्नोति एवं नपुंसकाच्च क्लीबादङ्गात् परसंज्ञः शी स्यात् इति शीभावः प्राप्नोति। अत्र वस्तुतः नित्यत्वात् नुमागमः एव पूर्वं क्रियते चेत् तर्हि औ स्थाने औ इत्यत्र नाम न इति औ इत्यस्य अवयवो भवति परादिः। तथा च किं स्यात् न औ इति सम्पूर्णस्य नाम नुं सहितस्य औ इत्यस्य स्थाने शीभावः
स्यात् तथा च नुमः श्रवणं न स्यात् इति अयं दोषः। तथा च नकारस्य श्रवणं न स्यात् इति परादित्वपक्षे शीभावे नकारप्रतिषेधो वक्तव्यः इत्येवं रीत्या अन्तिमः अर्थात् सप्तमः अयं दोषः वर्तते परादित्वपक्षस्वीकारे। अतः परादित्वपक्षोऽपि न युज्यते इति सिद्धम्। इदानीम् अत्र उच्यते भोः नैष दोषः निर्दिश्यमानस्यादेशा भवन्ति इत्येवं न भविष्यति। भोः पूर्वं ये षड् दोषाः भवता उक्ताः ते तु सन्ति, किन्तु अन्तिमः दोषः यः उक्तः स तु वारयितुं शक्यते। कथम् इत्युक्ते निर्दिश्यमानस्यादेशा भवन्ति इति नाम भवतः आक्षेपः कः इति चेत् त्रपु औ जतु औ इति स्थिते नित्यत्वात् नुम् आगमः एव आदौ क्रियते चेत् नुम् सहितस्य औ इत्यस्य स्थाने शी आदेशः स्यात् नपुंसकाच् इति सूत्रेण। तथा च लकारस्य श्रवणं न स्यात् इति न दोषः। कुतः इत्युक्ते सूत्रकारैः किमुक्तम् औङ आपः इति सूत्रे अनुवर्तमाने नपुंसकाच क्लीबादङ्गात् परस्य औङः शी स्यात्। अतः औ इत्यस्यैव शी आदेशः भवति, नकारस्य शी आदेशः न भवति इति। किञ्च इयं परिभाषा अवश्यं स्वीकरणीया भवति। कुतः इत्युक्ते यथा पादः पत् इति सूत्रम्, पाच्छब्दान्तं यदङ्गं भम् तदवयवस्य पादित्यस्य पद् आदेशः स्यात् इति सूत्रार्थः। यथा पादः पादौ पादाः पादं पादौ पदः पादान् विकल्पते। इदानीं सुपाद् इति शब्दः वर्तते, नाम शोभनौ पादौ यस्य सः सुपाद् येषान्ति सुपादः। अत्रापि सुपाद् शस्। इदानीम् अत्रापि पादः पदे सूत्रानुसारेण पदु इत्यस्य अनेकाल्त्वेन अनेकाल्शि सर्वसूत्रेण सर्वादेश कृते सम्पूर्णस्य सुपाद् इत्यस्य स्थाने पद आदेश कृते सुशब्दः न श्रूयेत। अतः सुशब्दस्य श्रवणार्थं तत्र इयं परिभाषा स्वीकृता व्याकरणशास्त्रे निर्दिश्यमानस्य आदेशः भवन्ति। निर्दिश्यमानस्य इत्युक्ते सूत्रकारेण निर्दिष्टस्य उच्चारितस्यैव स्थाने आदेशः भवन्ति। पादः पदे सूत्रे सूत्रकारेण पाद् इति शब्दः उच्चारित इति हेतोः सुपाद् इत्यत्रापि सु इत्यंशं विना केवलं पाद् इति शब्दस्यैव स्थाने पदादेशः भवति। तेन सुपादं सुपादौ सुपदः इत्येव भवति, न सम्पूर्णस्य सुपाद् इत्यस्य स्थाने पदादेशः भवति इति परिभाषा आश्रिता। तद्वत् अत्रापि यद्यपि नुम् सहितस्य औ इत्यस्य शीभावः प्राप्नोति इत्युक्तं न। कुतः इत्युक्ते निर्दिश्यमानस्य आदेशः भवन्ति इति औ इत्यस्यैव निर्दिश्यमानत्वेन तस्यैव आदेशः भवति इति हेतोः नुमः श्रवणं भवत्येव इति। सत्यं भोः पुनः इदानीं दोषः अस्त्येव। कथम् इत्युक्ते भवता किमुक्तं निर्दिश्यमानस्य आदेशः भवन्ति। तथा च नपुंसकसूत्रस्य अर्थः कः? क्लीबादङ्गात् परस्य औङः शीयस्य। क्लीबङ्ग अङ्गं भवति त्रपु जतु औ इति प्रत्ययः, किन्तु तयोर्द्वयोर्मध्ये आगमः अत्र व्यवधायकत्वेन वर्तते। अतः निर्दिश्यमानस्य औ इत्यस्य निर्दिश्यमानस्य प्रातिपदिकस्य मध्ये न इति वर्तते हेतोः यस्तर्हि निर्दिश्यते तस्य न प्राप्नोति। कस्मात्? न मा व्यवहितत्वात् इति पुनः दोषः अत्र उक्तः इति चेत् अतः अयत्र तु दोषः नास्ति इत्युक्तम्। इदानीम् एतेषां दोषाणां सद्भावात् परादित्वपक्षः न युज्यते इति हेतोः पूर्वान्तत्वपक्षयो स्वीकृतः। इदानीं सर्वेपि एते दोषाः वार्यन्ते। कथम् इत्युक्ते आदौ त्रपुणे जतुने इत्यत्र सर्वत्र इदानीं पूर्वोक्तेषु स्थलेषु यदा अयं नुमागमः मिदागमः पूर्वान्तः भवति, नाम नकारान्तः जातः, इकारान्तः नास्ति, उकारान्तः नास्ति इति हेतोः
शेषोघ्यसूत्रेण घिसंज्ञा नास्ति तदभावे घित्वाभावेन गुणस्य प्रसंगो नास्ति। एवम् अतिसखैन इत्यत्रापि नाम तत्र नकारस्य अनुमागम संबन्धिनः नकारस्य पूर्वान्तत्वपक्षे नकारान्तमिदं प्रातिपदिकं जातम् अजन्तत्वं नास्ति इति हेतोः अचोङ्गिसूत्रेण वृद्धेः प्रसंग एव नास्ति। द्वितीयः दोषः वारितः। एवं त्रपुणि जतुनि सप्तम्यन्तस्थले पूर्वोक्तया रीत्या यदा प्रातिपदिकस्य पूर्वान्तः अनुमागमः भवति पूर्वोक्तया रीत्या घ्यसंज्ञा नास्ति इति हेतोः अच्चघ्य इति सूत्रेण औत्वं यत् प्राप्तं तस्य प्राप्तिरेव नास्ति तद् वार्यते। एवं कुण्डानि इत्यादौपि कुण्डन् वनन् इत्यत्र नान्तत्वम् अस्त्येव इति हेतोः सर्वनामस्थाने चासंबुद्धिसूत्रेण दीर्घः सिद्ध्यत्येव। तातापिण्डानाम् इत्यादौपि तान् तान् इत्यत्र नव पूर्वान्तत्वपक्षे अयं नकारः यदा पूर्वान्तः जातः अवश्यं तत्र नलोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञं यत् पदं तदन्तस्य नकारस्य लोपः इति लोपः प्रवर्तते एव। एवं दिशन्तपः इत्यादौ मुमः पूर्वान्तत्वेन मान्तत्वं भवति इति हेतोः मनो पदान्ते मकारः अस्ति मोनुस्वारसूत्रेण अनुस्वारः सिद्ध्यत्येव। अन्तिमः त्रपुणी जतुनि इत्यादौ नुमः यदागमास्तद्गुणीभूतास्तद्गुणे गृह्यन्ते इति न्यायेन अंग अवयवः भवति इति हेतोः शी प्रवर्त। इदानीं पूर्वं तु दोषः उक्तः परादित्वपक्षे पूर्वान्तत्वपक्षे तु अयं नुमागमः त्रपुणी इत्यत्रपुन् इति पूर्वं किमुक्तं मध्ये नकारः व्यवधायकत्वेन अस्ति इति न। कुतः यदा अयं पूर्वान्तः भवति यदागमास्तद्गुणीभूतास्तद्गुणे गृह्यन्ते इति नियमानुसारेण तदवयत्वेन गृहीतत्वात् अत्र अवश्यं शीभावः प्रवर्तते इत्येवं पूर्वान्तत्वपक्षे पूर्वोक्ताः सर्वेपि सप्तापि दोषाः वारिताः इति हेतोः अयं पक्षः स्वीकर्तुं शक्यते इति सिद्धान्तः। सत्यं भोः किन्तु पूर्वान्तत्वपक्षे इतः पूर्वमुक्ताः सर्वेपि दोषाः वारिताः महान् सन्तोषः। किन्तु पूर्वान्ते नपुंसकोपसर्जनह्रस्वत्वं द्विगुस्वरश्च यदि पूर्वान्तः नपुंसकोपसर्जनह्रस्वत्वं द्विगुस्वरश्च न सिद्ध्यति नपुंसकोपसर्जनह्रस्वत्वम् आराशस्त्रिणी धानाशष्कुलिनी निष्कौशाम्बिनी निर्वारणसिनी द्विगुस्वर पंचारत्नी दशारत्नी नुमि कुर्ते अनजन्तत्वादेते विधयः न प्राप्नुवन्ति इति भाष्यपङ्क्तयः। एतासां पंक्तीनाम् अर्थः विवरेत्। आद्यः दोषः अत्र दोषद्वयमुक्तं पूर्वान्तत्वपक्षे। कथं धानाश्च शष्कुलयश्च एतेषां समाहारः इत्यस्मिन्नर्थे चार्थे द्वन्द्वः इति सूत्रेण द्वन्द्वसमासः क्रियते। तदनन्तरं जातिरप्राणिनाम् अप्राणिवाचकाः एते धाना शष्कुली इत्यादयः शब्दाः। अतः जातिरप्राणिसूत्रेण एकवद्भावः भवति स नपुंसकम् इति समाहारे द्विगुः द्वन्द्वश्च नपुंसकं स्यात् इति नपुंसकलिङ्गे भवति। इदानीं धाना शष्कुलिनी औ नुमि पूर्वान्तत्वेन वस्तुतः प्रातिपदिकं धाना शष्कुली नुमागमः कृतः। भवद्भिः कथं सिद्धान्तः प्रतिपाद्यते इत्युक्ते पूर्वान्तः अयं भवति। पूर्वान्तत्वे नकारान्तत्वम् अस्ति। यदा नकारान्तं प्रातिपदिकं जातम् अजन्तं प्रातिपदिकमिदं न भवति इति हेतोः वस्तुतः शष्कुली इति शब्दः ईकारान्त ह्रस्वो नपुंसके प्रातिपदिकसूत्रेण ईकारस्य ह्रस्वः कर्तव्यः। कदा कर्तुं शक्यते? क्लीबे अजन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति। यदा अयं नुमागमः पूर्वान्तत्वेन स्वीकृतः अजन्तः नास्ति नाम धाना शष्कुलीन् इत्युक्ते हलन्तं भवति इति हेतोः ह्रस्वः न स्यात्। एवं आराशस्त्रिणी निष्कौशामनि इत्यादौ सर्वत्रापि यदि नुमागमः पूर्वान्तः भवति तर्हि अजन्तत्वाभावात् ह्रस्वो नपुंसके प्रातिपदिकसूत्रेण ह्रस्वः न प्राप्नोति इति दोषः। द्वितीयः दोषः पंच अरत्नयः प्रमाणम् अनयोः इत्यर्थे तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण द्विगुसमासः क्रियते। तथा च पंचारत्नि इति सम्पन्नं द्विगुसमासे
प्रमाणे द्वयस्य च दग्धने मात्रचः नाम पञ्चारत्नयः प्रमाणम् इति अत्र मात्रच् प्रत्ययः क्रियते प्रमाणे लो द्विगोर्नित्यम् इति वार्तिकेन तस्य मात्रच् प्रत्ययस्य लुकि कृते सति पञ्चारत्नि इत्येव अस्ति ततः प्रथमाविभक्ति एकवचने द्विवचने क्षन्तव्यं द्विवचने द्वितीयाविभक्तिद्विवचने वा औप्रत्यये कृते इदानीं पूर्वोक्तया रीत्या इकोचि विभक्तौ नुम् आगमः क्रियते यदा नुमागमः क्रियते पञ्चारत्निन् इति नान्तं जातम् अत्र कश्चन स्वरः इष्टः इगन्त काल कपाल भगाल शरावेषु द्विगौ इति सूत्रेण द्विगुस्वरः इष्टः अयमेव पूर्वपदप्रकृतिस्वरः इत्युच्यते नाम यत्र प्रातिपदिकम् इगन्तं भवति तदानीमेव अयं स्वरः प्रवर्तते यदा नुमागमः पूर्वान्तः जातः इगन्तं प्रातिपदिकं नास्ति नकारान्तं वर्तिते हेतोः अयं स्वरः न स्यात् अतः मिदागमानां पूर्वान्तत्वपक्षे यद्यपि पूर्वोक्ताः सप्तदोषाः वारिताः किन्तु इदं दोषद्वयम् अत्र कथं वा वारयितुं शक्यते इत्याक्षेपः अस्ति अत्र समाधानम् उच्यते भोः उभयत्रापि दोषः नास्ति न वा बहिरङ्गलक्षणत्वात् न वा एष दोषः किं कारणं बहिरङ्गलक्षणत्वात् बहिरङ्गोऽनुम् अन्तरङ्गा एते विधयः असिद्धं बहिरङ्गमन्तरङ्गे द्विगुस्वरे भूयान् परिहारः सङ्घातभक्तोऽसौ नोत्सहते अवयवस्य इगन्ततां विहन्तिमिति कृत्वा द्विगुस्वरो भविष्यति अत्र कथं दोषवारणम् इत्युक्ते भवता किमुक्तं धानाशष्कुली औ इत्यत्र नुमागमः प्राप्नोति एवं शी आदेशस्य प्राप्नोति इति किन्तु बहिरङ्गः नुम् अन्तरङ्गः ह्रस्व इति हेतोः अन्तरङ्गे ह्रस्वे कर्तव्ये बहिरङ्गस्य नुमः असिद्धत्वात् आदौ नुमः अप्रवृत्य ह्रस्वः प्रवर्तते तदनन्तरं नुमागमः प्रवर्तिते हेतोः न दोषः द्विगुस्वरोपि एवमेव अत्रापि यदा नाम स्वरः प्राप्नोति नुमागमस्य प्राप्नोति अन्तरङ्गत्वात् स्वर एव क्रियते तेन तदनन्तरं नुम् क्रियते न दोषः इत्येकः परिहारः एवम् अन्योपि परः तद् वक्तुं शक्यते सङ्घातभक्तः असौ नाम अयं नुमागमः यदा यः कृतः पञ्चारत्नि शब्दे अयं नकारः समुदायस्य अवयवः भवति न तु इकारस्य इति हेतोः अवयवस्य इगन्ततां विहन्तुं न प्रभवति इति हेतोः द्विगुस्वरोऽपि भविष्यति इति यद्दोषद्वयमुक्तं पूर्वान्तत्वपक्षे इदं दोषद्वयं वारयितुं शक्यते इति हेतोः पूर्वान्तत्वपक्षे स्वीकारे नास्ति कश्चित् दोषः इति सिद्धम् अन्ते अस्य पाठस्य सारः एवं वक्तुं शक्यते परादित्वपक्षे त्रपुणे जतने इत्यादौ गुणः प्राप्नोति अतिसखैनि इत्यत्र वृद्धिः त्रपुणि इत्यादौ औत्वञ्च प्राप्नोति कुण्डानि इत्यादौ दीर्घा न प्राप्नोति तातापिण्डानाम् इत्यादौ रणोपस्य वहंल्यः इत्यादनुस्वारस्य च अनापत्तिः त्रपुणि जतनि इत्यादौ शीभावः न प्राप्त इति तप्सदोषाः प्रोक्ताः अतः पूर्वान्तत्वपक्षः स्वीकृतः तत्रापि दोषद्वयं प्राप्तं किन्तु वारितम् अनया रीत्या मिदचोऽन्त्यात् परः इति सूत्रे पूर्वान्तत्वपक्ष एव स्वीकरणीयः इति भाष्यकाराणां परमः सिद्धान्तः एतावता अयं पाठः समाप्तः इति शम्।